व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नः स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैर्निशभिः प्लावयन्माम् आविर्भूयात्तनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतत् संस्कृतशौर्यम् आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अद्य शेषात् कर्तरि परस्मैपदम् इति सूत्रस्य व्याख्यानं वर्तते। भाष्ये सिद्धान्तकौमुद्यां शेष इति पदस्य उक्तादन्यः शेष इत्यर्थस्य सत्वात् अत्र उक्तः कः वर्तते? उक्तः वर्तते परस्मैपद नियामकानि यानि सूत्राणि सन्ति तेषां यानि निमित्तानि तेषां ग्रहणं वर्तते। अस्मात् धेतोः शेषात् आत्मनेपदनिमित्तहीनात् धातोः कर्तरि परस्मैपदं नियम्यते इति सूत्रार्थः संजायते। अत्र शेषात् इति यत् कथनं वर्तते, शेषात् इति पंचम्यन्तं पदं, कर्तरि इति सप्तम्यन्तं पदं, परस्मैपदम् इति प्रथमान्तम्। एवं रूपेण एतत् सूत्रं त्रिपदात्मकं वर्तते। अत्र भाष्यकारेण अत्र आक्षिप्यते शेषात् इति यत् पंचम्यन्तं वर्तते तत् पंचम्यन्तेन पदेन एतस्य अत्र विधानं भवेत्, नाम आहुषि सप्तम्यन्तेन पदेन शेषे इत्यनेन अत्र विधानं स्यात् इति धिया अत्र जिज्ञासा भवति। शेषवचनं पंचम्या चेदर्थे प्रतिषेधः। यतोहि यः नियमः भवति तर्हि शब्दनियमः अर्थनियमः इति एवं रूपेण दृश्यते। एवमेव तत्र प्रकृतिनियमः प्रत्ययनियमः इत्यपि अत्र विचारः भवति। फलतः अत्र शेषवचनं पंचम्या चेत् अर्थे प्रतिषेधः इति वार्तिककारस्य आक्षेपः भवति। एतस्य आक्षेपस्य स्वरूपम् अत्र व्याख्याति भगवान् भाष्यकारः। शेषवचनं पंचम्या चेत् अर्थे प्रतिषेधो वक्तव्यः। भिद्यते कुसूलः स्वयमेव छिद्यते रज्जुः स्वयमेव इत्यस्य तात्पर्यं किम्? अर्थात् अत्र शेषात् कर्तरि परस्मैपदम् इति यत् सूत्रं वर्तते तत्र शेषात् आत्मनेपदनिमित्तहीनात् इति कथनमस्ति। अत्र स्वरूपं भवति देवदत्तः कुसूलं भिनत्ति। तो देवदत्तः कुसूलं किं भिनत्ति? अत्र तु यत् कुसूलः भवति स एवं भूतः यत् केवलं तस्य कुठारादि प्रहारेण एव स्वयमेव तस्य भेदनं भवति। अर्थात् तस्य सारल्यं तस्य कुसूलस्य कर्मणः अतीव सौकर्यं वर्तते। सौकर्यातिशयद्योतनायम् अत्र यत् कर्म भवति कुसूलः सः तत्र तत्सौकर्यातिशयेन स एव कर्ता भवति। अतएव कर्म एव कर्ता यत्र एतस्मिन् प्रकरणे कर्मकर्ता इति भवति। तत्र कर्मवत् कर्मणा तुल्यक्रिया इति सूत्रेण अत्र कर्मभावः भवति। भावकर्मणित्वेन आत्मनेपदस्य विधानसत्वात् भिद्यते कुसूलः स्वयमेव इत्यादि स्वरूपं तस्य सिद्ध्यति। अत्र कुसूलस्य कर्मशास्त्रातिदेशेऽपि अत्र तन्निष्ठं यत् कर्तृत्वं वर्तते, स्वाश्रयं कर्तृत्वं तत् अनिवृत्तं भवति। अतः अत्र भावकर्मणो इति सूत्रम् अत्र परत्वात् प्रबाध्य अत्र परस्मैपदस्य विधानं करणीयम्। तत्र परस्मैपदस्य विधानं न भवेत् इति कृत्वा
अत्र प्रतिषेधः अर्थे प्रतिषेधः वक्तव्यः इति भगवतः कात्यायनस्य कथनं वर्तते चेत् अत्र सप्तम्यन्ते निर्देशः सप्तम्यन्तेन अत्र स्वरूपं क्रियते शेषे पंचम शेषे कर्तरि प्रश्नपदम् इति तदा तु न भवति दोषः यतो सप्तम्यन्ते निर्देशे शेषपदेन कर्तरि विशेष्यमाणे यत् शेषे कर्तरि प्रश्नपदम् इति स्यात् तर्हि कर्मकर्तुः यदा कर्मवत् भावः भवति तर्हि कर्मशास्त्रातिदेशात् आत्मनेपदविधौ उपयोगात् अशेषत्वात् अत्र परस्मैपदो न भवति कर्ते भाव कर्मणि इति सूत्रेण अत्र कर्मभाव तत्र परस् आत्मनेपदस्य विधानं भवति इति कश्चनस्य आशयः वर्तते भगवतः भाष्यकारस्य इति कैयटः एतस्य स्वरूपं व्याख्यातवान् भवतूनां यदा सप्तम्यन्ते निर्देशे सति न कश्चन दोषः तर्हि सप्तम्यन्ते निर्देशः करणीयः इति धिया भाष्यकारः कथयति एवं तर्हि शेषे इति वक्ष्यामि अर्थात् शेषे कर्तरि प्रश्नवित्येव सूत्रमस्ति एतस्मिन् विषये तत्र वार्तिककारः कथयति शेषे कर्तरि प्रश्नपदविचेत् इत्थंभूतं सूत्रं भवति सप्तम्या चेत् प्रकृतेः प्रतिषेधः सप्तम्यत्वे निर्देशः शेषे इति रूपेण यदा क्रियते तर्हि प्रकृतेः प्रतिषेधो वक्तव्यः आस्ते शेते च्यवन्ते प्लवन्ते इत्यत्रापि प्रतिषेधः कथनीयः भवति कथम् अत्र किमस्ति अत्र प्रत्ययनियमे प्रकृतीनाम् अनियमात् यदा प्रत्ययनियमः भवति यत् शेषात् परस्मै तत्र प्रत्ययनियमे प्रकृतीनाम् अनियमात् प्रत्ययस्य नियमः भवति तत्र प्रकृतीनां नियमः न भवति तत्र कापि प्रकृतिः भवितुम् अर्हति यथा अत्र अनुदात्ते गिदादि याः प्रकृतयः सन्ति ताः यथा अत्र याः सन्ति अथवा आत्मनिपत्तिहीनाः याः प्रकृतयः सन्ति अत्र अविशेषात् यथा आत्मनिपत्तिहीनाः याः प्रकृतयः सन्ति ताभ्यः यथा परस्मैपदं भवति तथैव तत्र अनुदात्तङित् प्रकृतयः याः सन्ति तत्र तस्मात् वाचकात् धातोः अपि अत्र परस्मैपदस्य विधानं भवितुम् अर्हति इत्येव व्याख्याति नागेश तत्र कैयटः प्रत्ययनियम प्रकृतीनाम् अनियमात् अनुदात्तङेभ्यः परस्मैपदम् प्राप्नोति अत्र किं करणीयं तर्हि प्रश्नः भवति शेषात् इति पदम् अत्र पंचम्यन्तं ग्राह्यं शेषे इति सप्तम्यन्तं पदं वा ग्राह्यं शेषात् इति पंचम्यन्तं पदं गृह्यते तर्हि अर्थे प्रतिषेधः शेषे इति सप्तम्यन्तपदं गृह्यते तर्हि प्रकृतेः प्रतिषेधः किं करणीयमत्र भवतूनाम् एवं करणीयं यत्र उभयोः सिद्धिस्य इति धिया तत्र वक्ति वार्तिककारः सिद्धं तु उभय निर्देशात् सिद्धमेतत् कथम् उभय निर्देशः कर्तव्यः अर्थात् पंचम्यन्तेन त्वे निर्देशः कर्तव्यः सप्तम्यन्तत्वे निर्देशः कर्तव्यः कथं तत्र निर्देशः स्यात् शेषात् शेषः एवं रूपेण अत्र कथनीयं भवेत् तेन उभयत्रापि दोषः न स्यात् कदाचित् शेषात् इति स्वरूपं कदाचित् शेष इति स्वरूपं तदा उच्यते यदा शेषात् इति शेषे इति वा स्वरूपम् उच्यते सूत्रेऽस्मिन् उभयोः निर्देशः क्रियते तर्हि कर्तृग्रहणं तत्र व्यर्थं स्यात् कर्तृग्रहणम् इदानीं किमर्थं स्यात् एतस्य किं प्रयोजनं भवितुमर्हति तदा तत्र एतस्मिन् विषये वार्तिककारः समाददाति कर्तृग्रहणम् अनुपराद्यर्थम् अर्थात् अत्र कर्तृग्रहणम् एवं
क्रियते यस्य अनुपराभ्यां क्रिया इति सूत्रे अनुवर्तनं भवति तदा तत्र कर्तरि अनुपूर्वकात् परापूर्वकात् क्रियाधातोः तत्र परस्मैपदस्य विधानं भवति कर्तृगामी क्रियाफले सत्यपि इत्यस्वरूपं भवति। इह मा भूत अनुक्रियते स्वयं पराक्रियते स्वयमेव अत्र परस्मैपदं न स्यात् एतदर्थम् अत्र कर्तृग्रहणं क्रियते यत् कर्तरि एव परस्मैपदं भवति तत्र भावे कर्मणि वा तत्र आत्मनेपदं न भवति एतदर्थम् अत्र कर्तरिग्रहणं करणीयम्। एतस्य व्याख्यानं कैयटः सम्यक् करोति। अनुपराभ्यां क्रिया इत्येतत् अशेषार्थम् आरब्धम् गन्धनादिषु कर्तव्यप्राय क्रियाफले च परस्मैपदार्थम्। अनुपराभ्यां क्रिया इत्येतत् अशेषार्थम् अर्थात् शेषार्थं नास्ति अशेषार्थं वर्तते तस्य आरम्भः। यत्र अशेषार्थेपि अर्थात् कर्तृगामी क्रियाफले सत्यपि अत्र परस्मैपदं स्यात् एतदर्थम् अनुपराभ्यां क्रिया इति सूत्रं वर्तते। गन्धनादिषु कर्तृगामी क्रियाफले तत्र परस्मैपदार्थं वर्तते तत्रापि कर्तृगामी क्रियाफले स्यात् तत्र हि असति कर्तृग्रहणे कर्म कर्तरि परस्मैपद प्रसंगः चेत् अत्र कर्तृग्रहणं न क्रियते तर्हि कर्म कर्तरि अपि परस्मैपदं स्यात्। सति तु कर्तृग्रहणे उत्तरत शेषग्रहणे स कर्तृग्रहणस्य चानुवृत्तौ सत्यां यदा अत्र कर्तृग्रहणं क्रियते तदा कर्तरि इत्यस्य अनुवर्तनं भवति तथैव शेष इत्यस्यापि अनुवर्तनं भवति। अनुपराभ्यां क्रिया इति सूत्रे फलतः अत्र शेषे कर्तरे परस्मैपदविधानात् कर्म कर्तरि अत्र विधानं भवति तेन अनुक्रियते स्वयमेव पराक्रियते स्वयमेव तत्र न कश्चन दोषः इति व्याख्यातवान् कैयटः। एतस्यैव तत्र व्याख्यानं नागेशेनापि कथितम्। अत्र पुनः विचारः भवति। भाष्यकारः कथयति सिद्ध्यति एवं रूपेण तत्र यदा शेषात् इत्यपि शेषे इत्यपि तत्र निर्देशद्वयं स्वीक्रियते तर्हि सर्वेषां प्रयोगाणां सिद्धिः भवितुमर्हति न कश्चन दोषः। किन्तु एकः दोषः भवति। कः दोषः? अत्र यत् सूत्रस्य स्वरूपं भगवता पाणिनिना उक्तं तत्र भेदः भवति। यत् सूत्रं वर्तते शेषात् कर्तरि परस्मैपदं भवता न्यासेन अत्र शेषात् शेषे कर्तरि परस्मैपदम् इति सूत्रस्य स्वरूपं स्यात् तर्हि सूत्रभेदः स्यात्। भाष्यकारः कथयति भवतु सूत्रभेदस्तु भवति किन्तु अस्माभिः यथा सूत्रं वर्तते तथैव न्यासः क्रियते यथा न्यासमेव अस्तु तत्र पुनः अपि पूर्वं दत्तं दोषं स्मारयति। ननु चोक्तं शेषवचनं पंचम्या चेत् अर्थे प्रतिषेधः अत्र अर्थे प्रतिषेधः स्यात् अर्थात् अत्र भिद्यते कुशूलः स्वयमेव छिद्यते रज्जुः स्वयमेव इत्यत्रापि परस्मैपदस्य विधानं स्यात् तस्य दोषस्य वारणाय किं करणीयम्? भाष्यकारः समादधाति अत्र कश्चन दोषः नास्ति। अत्र कर्तरि कर्म व्यतिहारे इति सूत्रम् इत्यतः प्राग् वर्तते तथा कर्तरि इत्यस्य तत्र कर्तृग्रहणं प्रत्याख्यायते तत्र किन्तु तत् प्रकृतम् इहानुवर्तिष्यते अर्थात यद्यपि कर्तरि कर्म व्यतिहार इति सूत्रे कर्तृग्रहणस्य आवश्यकता न भवति तथापि उत्तरार्थं तत्र कर्तरि इति ग्रहणं चरितार्थं भवति। इति कृत्वा अत्र तस्य कर्तरि इति पदस्य अत्यनुवर्तनं क्रियते। तेन यदा तस्य अनुवर्तनं भवति तदा शेषात् कर्तरि कर्तरि इति स्वरूपं सूत्रस्य तत्र स्यात्। शेषात् कर्तरि कर्तरि परस्मैपदम् अत्र कर्तरि कर्तरि इत्यस्य किं तात्पर्यं स्यात्? कीदृशं तस्य व्याख्यानं करणीयं भवेत्? उच्यते कर्तैव यः कर्ता तत्र यथा स्यात् कर्ता चान्यश्च कर्ता तत्र मा भूत्। अर्थात कर्तैव कर्ता कर्ता एव यत्र भवति कर्ता यत्र कर्म न भवति अथवा यत्र कर्म कर्ता न भवति यथा विद्यते कुशूलः स्वयमेव छिद्यते रज्जुः स्वयमेव इत्यत्र कर्म कर्ता भवति अत्र कर्ता एव कर्ता स्यात् यत्र कर्म कर्ता न भवेत्। अत्र किमस्ति? विद्यते कुशूलः स्वयं छिद्यते रज्जुः स्वयमेव इत्यत्र अत्र कर्म एव कर्ता वर्तते
कर्ता एव कर्म नास्ति इति कृत्वा अत्र प्रवृत्तिः न भवति। तस्मात् हेतोः कर्तरि कर्म व्यतिहार इति सूत्रात् कर्तरि इति पदस्य अत्र अनुवर्तनं विधाय आत्मनेपदहीन धातोः कर्ता एव यत्र कर्ता तत्र परस्मैपदस्य तस्मात् धातोः परस्मैपदस्य नियमनं भवति इति सूत्रस्य स्वरूपं सिद्ध्यति। इत्थं भगवता भाष्यकारेण एतत् सूत्रं व्याख्यातम्। अपरं सूत्रं वर्तते अनुपराभ्यां क्रिया। अनुपराभ्यां क्रिया इति सूत्रस्य अर्थः अत्र सिद्धान्तकौमुद्यां दत्तः वर्तते। कर्तृगे फले गन्धनादौ च परस्मै पदार्थम् इदम्, अर्थात् यत्र कर्तृगामी क्रियाफलं भवति अथ च गन्धनावक्षेपण इत्यादि अर्थाः यत्र तत्र वाच्यत्वेन स्थिताः भवन्ति तत्र तस्मात् धातोः परस्मैपदस्य नियमनं भवति। यदा सूत्रं वर्तते अत्र किमस्ति तत्र अनुकरोति पराकरोति एवं रूपेण अत्र एतस्य स्वरूपं वर्तते। इत्थम् अत्र एवं अत्र विचारे सति अत्र पुनः तत्र किमपि तत्र सोपानं व्याख्यानं भगवता भाष्यकारेण अत्र कृतमस्ति। अत्र एतस्य सूत्रस्य विषये तत्र चिन्तनमस्ति, प्रयोजनम् अत्र चिन्त्यते। किम् एतस्य सूत्रस्य प्रयोजनं, किमर्थम् इदमुच्यते इति भाष्यकारस्य कथनमस्ति। अत्र भाष्यकारः एतस्य व्याख्यानं कुर्यात् ततः पूर्वमेव वार्तिककारस्य कथनमस्ति परस्मैपदप्रतिषेधात् क्रियादिषु विधानम्। परस्मैपदप्रतिषेधात् क्रियादिषु परस्मैपदप्रतिषेधात् क्रियादिषु परस्मैपदं विधीयते। यतो हि यत्र यदा कर्तृगामी क्रियाफलं भवति तदा क्रियाधातोः आत्मनेपदस्य विधानं तत्र परस्मैपदस्य तत्र प्रतिषेधः भवति। तो यत्र परस्मैपदस्य प्रतिषेधः क्रियादिषु वर्तते तत्रापि परस्मैपदं स्यात्। एतदर्थम् एकसूत्रम् आवश्यकं वर्तते। यतो हि तत्र परस्मैपदस्य प्रतिषेधः कुत्र भवति तो स्वरितैताः कर्तृभिप्राय क्रियाफलं। यत्र क्रियाफलं कर्तृगामी वर्तते तथा तस्मात् क्रियधातोः य एवं भूताः ये धातवः स्वरितैताः सन्ति इतः सन्ति तेभ्यः धातुभ्यः आत्मनेपदस्य नियमनं प्राप्नोति। किन्तु तत्सूत्रं प्रबाध्य अनेन सूत्रेण अनुपराभ्यां क्रिया इत्यनेन अत्र परस्मैपदस्य नियमनं भवति। एतदर्थम् एतत् सूत्रं वर्तते। भाष्यकारः पृच्छति किं भवान् यत् एतत् सूत्रस्य विषये व्याख्यातवान्, किन्तु वस्तुतः एतत् सूत्रस्य एतत् प्रयोजनं भवितुमर्हति वा अथवा न भवितुमर्हति इति प्रश्नः भवति। एतस्मिन् विषये अत्र भाष्यकारः कथयति किं तर्हि, अर्थात् प्रयोजनं तस्तेव इत्यत्र। तत्र आत्मनेपदप्रतिषेधः अप्रतिषिद्धत्वात् उच्यते। तत्र आत्मनेपदस्य प्रतिषेधो वक्तव्यः। आत्मनेपदस्य प्रतिषेध अनुपूर्वात् क्रियधातोः कर्तृगामी क्रियाफले सत्यपि यत्र आत्मनेपदस्य विधानं भवति तस्य प्रतिषेधः स्यात्। अतः अत्र एतत् सूत्रं वक्तव्यं वर्तते। किं कारणं तद् उच्यते अप्रतिषिद्धत्वात्। तत्र तस्य प्रतिषेधः नास्ति आत्मनेपदस्य। यदि स्वरितैताः कर्तृक्रियाफले इत्यनेन आत्मनेपदस्य नियमनं भवति तस्य प्रतिषेधः न भवति। एतस्मिन् सूत्रे सति तु तस्य प्रतिषेधः स्यात्। एतदर्थम् एतत् सूत्रं वर्तते। न हि आत्मनेपदं प्रतिषिध्यते किं तर्हि परस्मैपदम् अनेन विधीयते। अत्र परस्मैपदस्य प्रतिषेधः अनेन सूत्रेण न भवति, अपि तु परस्मैपदस्य नियमनं भवति अत्र अनेन सूत्रेण। एतत् सूत्रस्य तात्पर्यं वर्तते यत्र एतेन सूत्रेण परस्मैपदस्य नियमनं स एतदर्थम् अत्र सूत्रं वर्तते। एतस्य भाष्यग्रन्थस्य अभिप्रायं वक्ति कैयटः
सः कथयति यत् अशेषत्वात् क्रियाः पूर्वेण नियमात् अप्राप्तं परस्मैपदम् अनेन प्रतिप्रसूयते इति अनुपरापूर्वात् करोतेः मौलेन विधिवाक्येन आत्मनेपद परस्मैपद प्रसंगः। अर्थात अत्र अशेषत्वात् यतोहि कर्तृगामिनि क्रियाफले सति अत्र आत्मनेपदस्य नियमनं भवति स्वतः कर्तृक्रियाफले इति सूत्रेण। अतः तत्र परस्मैपदस्य बाधा तत्र परस्मैपदम् अप्राप्तं भवति। अनेन सूत्रेण किं क्रियते? अनुपूर्वकात् परापूर्वकात् क्रियाधातोः कर्तृगामिनि क्रियाफले सत्यपि अत्र परस्मैपदस्य नियमनं भवति इति एतस्य सूत्रस्य तात्पर्यम्। अर्थात् तत्र अनेन विधिवाक्येन आत्मनेपद स्थाने परस्मैपदस्य तत्र विधानं भवति। अत्र नियमापकरणद्वारेण विधानं प्रतिप्रसवनं भवति इति प्रसवस्य तत्र तात्पर्यं दीयते। विधीयते नियमापकरणद्वारेण प्रतिप्रसूयते, अर्थात् नियमस्य अपाकरणं विधाय अनन्तरम् अनेन सूत्रेण परस्मैपदस्य नियमनं विधीयते, तदेव प्रतिप्रसवम्। अत्र वार्तिककारः कथयति न वा द्वितादिभ्यो वा वचनात् उच्यते अयं दोषः न भवितुमर्हति। न वा एष दोषः। किं कारणं? द्वितादिभ्यो वा वचनात्। अत्र तदयं यदयं द्वितादिभ्यो वा वचनं करोति तद्ज्ञाप्यते आचारः न परस्मैपद विषये आत्मनेपदं भवति। अत्र सूत्रं यत् वर्तते यत् अत्र द्वितादिभ्यो परस्मैपदम् इत्यत् सूत्रं वर्तते, तेन सूत्रेण अत्र तस्य नियमस्य विधानात् यदयं द्वितादिभ्यो वा वचनात् द्वितादिभ्यो अत्र द्वितादिभ्यो द्वितादि इत्यादि सूत्रेण यत्र विकल्पेन यत् अत्र यतो अत्र वा इति कथनं वर्तते द्विभ्यो लुङि अत्र अग्रे सूत्रमस्ति। द्विभ्यो लिङ् इत्यादि सूत्रेण यत् अत्र द्वितादिभ्यः विकल्पेन विधानं यद् वर्तते तद् ज्ञाप्यते आचार्यः न परस्मैपद विषये आत्मनेपदं भवति। अत्र परस्मैपद विधाने आत्मनेपदस्य विधानं न भवति इति वा वचनस्य कथनस्य आशयम् अत्र प्रस्तौति अत्र भगवान् भाष्यकारः। अत्र विषये तत्र कैयटः कथयति द्विभ्यो लुङि इत्यत्र अन्तरेणापि वा वचनानुवृत्तिं परस्मैपद प्रतिप्रसवात् उभयस्मिन् सिद्धे स्वरितत्वेन वा वचनानुवृत्तिर्लिङ्गं परस्मैपद प्रतिप्रसवे आत्मनेपदाभावस्य। अत्र एवमस्ति यत् अत्र कथयामि तावत् अत्र द्विभ्यो लुङि इति सूत्रमस्ति। एतस्य वृत्तिर्वर्ते द्वितादिभ्यो लुङः परस्मैपदं वा स्यात् इति कथनं वर्तते। यद्यपि द्विभ्यो लिङ् इति सूत्रे तावत् वा इति शब्दः नास्ति, तर्हि यदयं द्वितादिभ्यो वा वचनं करोति तद्ज्ञाप्यते न परस्मैपद विषये आत्मनेपदं भवति इति कथनं भाष्यकारस्य कथं
तत्र चरितार्थं भवति। यद्यपि सूत्रं द्विभ्यो लुङ् इत्येव सूत्रं वर्तते। अतः अत्र कथम अत्र वावचनस्य इति विशेष शंका वर्तते इत्यस्मिन् विषये कैयटः व्याख्याति। द्विभ्यो लिङ् इत्यत्र अन्तरेणापि वावचनानुवृत्तिं परस्मैपद प्रतिप्रसवात् उभयस्मिन् सिद्धे स्वरितत्वेन वावचनानुवृत्तिर्लिङ्गं परस्मैपद प्रतिविषये आत्मनेपदाभावस्य। यद्यपि अत्र वाग्रहणं नास्ति तर्हि अनुवृत्तिरपि न स्यात्। पुनः अत्र वावचनं कथं वर्तते तो परस्मैपद प्रतिप्रसवात् उभयस्मिन् सिद्धे, परस्मैपद प्रतिप्रसवात् अत्र उभयस्य सिद्धिर् अत्र सिद्धा भवति। स्वरितत्वेन अत्र वावचनानुवृत्तिः अत्र लिङ्गं परस्मैपदप्रत्यये आत्मनेपदाभावस्य इति वर्तते। एतस्य विषये कैयट नागेशः कथयति वाक्यशः इति सूत्रात् अत्र द्विभ्यो लिङ् इति सूत्रे वाग्रहणम् अनुवर्तते। तदादायैव अत्र वावचनानुवृत्ति वा अत्र यदयं द्वितादिभ्यो वावचनं करोति तद् ज्ञापयति न परस्मैपदे विषये आत्मनेपदं भवति इति तत्र तात्पर्यं वर्तते। यद्यपि अत्र कश्चन भेदः प्रतीयते, यतोहि अत्र द्विध्वलिङ् इत्यन्तरेणापि वावचनानुवृत्तिं परस्मैपद प्रतिप्रसवात् उभयस्मिन् सिद्धे स्वरितत्वेन वावचनानुवृत्तिर्लिङ्गं परस्मैपदविषये आत्मनेपदाभावस्य इति रूपेण व्याख्याति कैयटः। अर्थात् अत्र यद्यपि वावचनानुवृत्तिर्नास्ति तथापि यत् परस्मैपदप्रसवं भवति अत्र तेन अत्र उभयोः सिद्धिर् अत्र जायते। तो स्वरितत्वेन वावचनानुवृत्तिः लिङ्गम् अत्र परस्मैपदविषये आत्मनेपदभावस्य अत्र स्वीक्रियते। तर्हि अत्र यद्यपि प्रतिप्रसवात् तथा अत्र वावचनम् अत्र स्वीकृते वावचनवृत्तिः अत्र लिङ्गत्वेन स्वीक्रियते इति कथनं वर्तते भगवतः कैयटस्य। नागेशः कथयति वाक्यशः इति सूत्रात् वा इत्यस्य अनुवृत्तिर् अत्र कर्तुं शक्यते। वाक्यशः इति यत् सूत्रं वर्तते तत् सूत्रं यदस्ति तत् प्रथमाध्यायस्य तृतीयपादस्य 90तमं सूत्रं वर्तते। किन्तु अत्र द्विभ्यो लिङ् इति सूत्रम् अत्र प्रथमाध्यायस्य तृतीयपादस्य 91तमं सूत्रं वर्तते। फलतः अत्र तस्मात् पूर्वात् सूत्रात् वाक्यशः इत्यस्मात् वा इत्यस्य अनुवृत्तिं स्वीकृत्य तथा व्याख्यातुं शक्यते। अर्थात् तत्र यद्यपि अत्र वा इति कथनं नास्ति तथापि पूर्वसूत्रात् वा इत्यस्य अनुवृत्तिं विधाय यत् अत्र विकल्पेन आचार्यः ज्ञापयति यत् परस्मैपदविषये आत्मनेपदस्य नियमनं न भवति, यतोहि अत्र उभयोः विधानम् अत्र शास्ति ग्रन्थकारः। अग्रे विचारः भवति आत्मनेपदनियमे वा प्रतिषेधः। आत्मनेपदनियमे वा प्रतिषेधः करणीयः। किं तात्पर्यम् एतस्य? आत्मनेपदनियमे वा प्रतिषेधः वक्तव्यः। आत्मनेपदस्य यत्र नियमनं वर्तते तस्मिन् विषये तत्र विकल्पेन प्रतिषेधः वक्तव्यः। अर्थात् स्वरितहितः कर्तृप्रायक्रियाफले आत्मनेपदं भवति, कर्तरि अनुपरभ्यां क्रियो न। किं तात्पर्यम्? अर्थात् यः एवं भूतः धातुः स्वरितेत् भवति इत् भवति तत्र क्रिया कर्तृभिप्रायक्रियाफले आत्मनेपदस्य नियमनं भवति, किन्तु स एव धातुः यदा अनुपूर्वकः परापूर्वकः भवति तदा तस्मात् क्रियधातोः आत्मनेपदस्य नियमनं न भवति। एवं रूपेण अत्र विचारः क्रियते। अनेन कः लाभः? अनेन लाभः भवति अनुपराभ्यां क्रिया इति सूत्रस्य तत्र पृथक् स्वरूपस्य आवश्यकता न भवति। स्वरितहितः कर्तृप्रायक्रियाफले अनुपराभ्यां क्रियो न इति एकमेव सूत्रं स्यात्।
इति कथनस्य आशयः। भाष्यकारः कथयति भवतु तदा तत्र पूर्वं तत्र अयं विचारः भवति एवं रूपेण न्यासेन तत्र कः लाभः पूर्वम् अयं विचारः करणीयः। अत्र एवं भवति कस्यचित् वाक्यस्य साक्षात् प्रतिषेधः दोषकरः। अत्र किं भवति यदा स्वरितयितः कर्तृक्रिया क्रियाफले इति सूत्रम् अनन्तरम् अनुपराभ्यां क्रिया इति सूत्रम् तदा साक्षात् तस्य सूत्रस्य बाधा भवति यदि अनुपूर्वकात् परापूर्वकात् क्रियधातोः परस्मैपदस्य नियमनं भवति इति विचारसत्वात् तदा साक्षात् शास्त्रस्य बाधा। यदा स्वरितयितः कर्तृक्रिया क्रियाफले अनुपराभ्यां क्रियो नो इत्येवम् एकमेव सूत्रं क्रियते तदा तत्र सः दोषः न भवति इति धियैव अत्र कैयटः प्रतिपादयति साक्षादात्मनेपदनिषेधे क्रियमाणे मूलविधेः प्रतिप्रसवाशंका न भवति। एवम् अत्र विचारः। यतोहि पूर्वं तत्र शेषात् कर्तरि प्रश्नपदम् इस सूत्रस्य स्थिति अनन्तरं स्वरितयितः कर्तरि क्रियाफले इस सूत्रेण तत्र कर्तृगामी क्रियाफले तस्य बाधा अनन्तरम् अनुपराभ्यां क्रियः इस सूत्रेण तस्य प्रतिप्रसवः एवं भूतः यः विचारः भवति तत्र सः दोषः भवति। तत्र भाष्यकारः कथयति भवतु नाम तत्र लक्ष्यसिद्धिः तु भवितुमर्हति किन्तु सूत्रस्य यत् स्वरूपं पाणिनिना कृतं वर्तते तत्र भेदः स्यात् सूत्रं तर्हि विद्यते। भाष्यकारः कथयति भवतु नाम यदा सूत्रभेदस्य प्रसङ्गः भवति तदा यथा यादृशं स्वरूपं सूत्रस्य वर्तते तथैव भवतु नाम अत्र न्यासान्तरस्य आवश्यकता नास्ति यथा न्यासमेव अस्तु इति विचारः भवति भाष्यकारस्य। पुनः अत्र आक्षेपः जायते ननु चोक्तं तत्रात्मनेपदप्रतिषेधो अप्रतिषिद्धत्वात् इति यः विचारः पूर्वं समागतः यत् आत्मनेपदनियमे तत्रात्मनेपदप्रतिषेधो अप्रतिषिद्धत्वात् तत्रात्मनेपदस्य प्रतिषेधः वक्तव्यः यत्र वै तत्र तस्य प्रतिषेधः नास्ति न हि आत्मनेपदं प्रतिषिध्यते अपितु अनेन सूत्रेण प्रश्नपदस्य विधानं भवति यत् कथनं वर्तते तस्य कथनस्य तत्र व्यर्थतापत्तिः स्यात् इति आक्षेपः भवति। उच्यते अत्र सः दोषः नास्ति परिहृतम् एतत् कथं परिहृतं न वा द्वितादिभ्यो वावचनात् अत्र द्विभ्यो लुङ् इति सूत्रे यत् वाक्यशः इति सूत्रात् वा इत्यस्य अनुवृत्तिं विधाय तथा विचारः उक्तः तेनैव तस्य समाधानं भवति फलतः सः दोषः अत्र न भवति। अथवा इदं तावत् अयं प्रष्टव्यः यः तथा कथयति तसः सः एतस्मिन् विषये प्रष्टव्यः स्वरितयितः कर्तृक्रियाफले आत्मनेपदं भवति इति परस्मैपदं कस्मात् न भवति। यदा कर्तृगामी क्रियाफलं भवति तदा तस्मात् धातोः आत्मनेपदस्य नियमनं भवति तस्मात् परस्मैपदस्य नियमनं कथं न भवति। उच्यते आत्मनेपदेन बाध्यते यतोहि परस्मैपदम् आत्मनेपदस्य बाधितं भवति। उच्यते अत्र यथैव तर्हि आत्मनेपदेन परस्मैपदं बाध्यते एवं परस्मैपदेन आत्मनेपदं बाधिष्यते। यथा अत्र शेषात् कर्तरि परस्मैपदम् इति सूत्रेण कर्तरि स्वरितेतः इतः धातोः यत्र कर्तृगामिनी क्रियाफले सति स्वरितयितः कर्तृक्रियाफले इति सूत्रेण शेषात् कर्तरि परस्मैपदम् इति सूत्रेण नियमितस्य परस्मैपदस्य यथा बाधा भवति तथैव अत्रापि स्वरितयितः कर्तृक्रियाफले इति सूत्रेण प्राप्तं यत् आत्मनेपदस्य नियमनं कर्तृगामिनी क्रियाफले सति तत्र अनुपराभ्यां क्रिया इति सूत्रेण तस्य बाधा भवति। तो अत्र तु उत्सर्गा वर्गाभ्यां
उत्सर्गापवादाभ्याम् एतत् सर्वं तत्र पाणिनिशास्त्रं प्रवृत्तं वर्तते। फलतः तथा स्वीकारे न कश्चन दोषः। अतः यथा अत्र परगामी क्रिया फले स्वरितः कर्तृ तत्र शेषात् कर्तरि परस्मैपदे सूत्रेण परस्मैपदस्य नियमनं भवति। कर्तृगामिनी क्रिया फले सति तत्र स्वरितः कर्तृक्रिया फले इति सूत्रेण परस्मैपदस्य नियमनं प्रबाद्य आत्मपदस्य नियमनं भवति। तथैव अनुपूर्वकात् परापूर्वकात् इतः क्रियधातोः प्राप्तं यत् आत्मपदस्य नियमनं तत् प्रबाद्य अनुपराभ्यां क्रियते सूत्रेण तस्य नियमनं भवति। एवं रूपेण प्रतिपादितं। फलतः अत्र न कश्चन दोषः। अग्रे सूत्रं वर्तते बुध युध नश जनेङ् कृ द्रु सृभ्यो णे। अर्थात बुध धातु, युध धातु, नश धातु, जन धातु, इंग धातु, कृ धातु, द्रु धातु, सृ धातु। यदा एतेभ्यः धातुभ्यः णिचः विधानं भवति तदा एतेभ्यः परस्मैपदस्य नियमनं भवति। यतो हि अत्र णिचश्च इति सूत्रेण णिजन्तात् कर्तृगामिनी क्रियाफले आत्मनेपदस्य नियमनं भवति। परगामिनी क्रियाफले तत्र परस्मैपदस्य नियमनं। तेन उभयलिङ्गत्वं जायते। किन्तु एतत् सूत्रं कथयति बुधादिषु ये अकर्मकाः अत्र एवं तत्र बुध युध नश जन इंग कृ द्रु सृ इति एते धातवः ण्यन्तावस्थायां तत्र एतेभ्यः परस्मैपदस्य नियमनं भवति इति अनेन सूत्रेण सूचितम्। एतस्य सूत्रस्य तत्र विचारः करणीयः भवति। कीदृशः विचारः तावदुच्यते। तो हि अत्र एतत् सूत्रं णिचश्च इत्यस्य अबाधः यथा पूर्वम् अस्माभिः उक्तम्। अत्र प्रश्नः भवति बुधादयः धातवः सकर्मकाः अपि सन्ति अकर्मकाः अपि सन्ति। तर्हि केषां ग्रहणं भवति अत्र इति प्रश्नः। बुधादिषु ये अकर्मकाः तेषां ग्रहणं किमर्थम्? ये सकर्मकाः सन्ति तेषां तु भवतु न। ये अकर्मकाः सन्ति तेषाम् अत्र ग्रहणं किमर्थं वर्तते इति प्रश्नः। उत्तरं भवति बुधादिषु ये अकर्मकाः तेषां ग्रहणं सकर्मकार्थम्। तो सकर्मकार्थम् अचित्तवत् कर्तृकार्थं वा इति अत्र वर्तते। बुधादिषु ये अकर्मकाः तेषां सकर्मकार्थं यतो हि ते यदा ण्यन्ताः भवन्ति तदा सकर्मकाः भवन्ति एते सकर्मकार्थम्। अतः येषां तत्र अचित्तवत् कर्तृकार्थं येषां तत्र अचित्तवत् कर्तृत्वं वर्तते तेषां ग्रहणार्थं वा वर्तते। यतो हि अग्रे अणौ अणौ अकर्मकात् चित्तवत् कर्तृकात् इति सूत्रम् अग्रे आगच्छति। तत्र अकर्मकात् चित्तवत् कर्तृकात् ण्यन्ता अण्यन्तावस्थायां तेभ्यः परस्मैपदस्य नियमनं भवति। किन्तु ण्यन्तावस्थायां तेभ्यः तत्र परस्मैपदस्य नियमनं न भवति इति कृत्वा अत्र बुधादिषु ये अकर्मकाः तेषां ग्रहणं स्यात् सकर्मकार्थम् अचित्तवत् कर्तृकार्थं वा। तो तेषां ग्रहणं तत्र अकर्मकाणां सकर्मकार्थम् अचित्तवत् कर्तृकार्थं वा एतत् सूत्रस्य आवश्यकता वर्तते। फलतः एतत् सूत्रम् आवश्यकम्। एतदेव व्याख्यानम् एतत् सूत्रस्य वर्तते। अग्रे सूत्रमस्ति अणावकर्मकात् चित्तवत् कर्तृकात् इति सूत्रमस्ति। एतस्य सूत्रस्य विषये किं विवेचनीयं वर्तते। अत्र एतत् सूत्रस्य पूर्वं कः अर्थः सः पूर्वम् अर्थः तस्य द्रष्टव्यः। अत्र एतस्य सूत्रस्य अर्थः भवति ण्यन्तात् परस्मै पदं स्यात्। अण्यन्तावस्थायां यः धातुः अकर्मकः भवति अथ च यस्य कर्ता तत्र चित्तवत् भवति अर्थात् चैतन्यः भवति तस्मात् परस्मैपदस्य नियमनं भवति।
यथा शेते कृष्णः तं गोपी ज्ञापयति। शेते कृष्णः तं गोपी ज्ञापयति इति स्वरूपं वर्तते। अत्र एवं स्वरूपं वर्तते। शीङ् धातुः अकर्मकः वर्तते। तत्र चित्तवत्कर्ता का भवति कृष्णः। तत्र चित्तवत्कर्तृकः हि कर्ता भवति तस्य अकर्मकावस्थायां तथा तत्र ण्यन्त विषये यह अकर्मकस्य धातोः अण्यन्तावस्थायां कर्ता स एव यस्य कर्म भवति तस्मिन् विषये ण्यन्तात् धातुः आत्मनेपदं परस्मैपदं स्यात्। अतः ण्यन्तः धातुः भवति ज्ञप्ति धातुः या ज्ञा धातुः, तस्मात् आत्मनेपदस्य परस्मैपदस्य नियमनं भवति। तेन शेते कृष्णः तं गोपी ज्ञापयति इत्यत्र परस्मैपदस्य नियमनं भवति। अत्र कश्चन विचारः भवति। अणौ अकर्मकादिति चुरादीनि च ण्यन्तात् परस्मैपदवचनम्। अण्यन्तावस्थायां यः अकर्मकः इति यत् कथनं वर्तते यत्र चुरादिभ्यो णिच् सत्यापाश्व इत्यादि सूत्रेण अत्र चुरादिगण पठितानां यत्र णिच् विधानं भवति तस्मात् ण्यन्त्यात् परस्मैपदवचनं परस्मैपदस्य विधानं स्यात् इत्यभियोक्तव्यम्। अर्थात् अण्यन्तावस्थां यः कर्मकः धातुः तस्मात् चुरादि णिच् यदा भवति तस्मात् ण्यन्तादपि परस्मैपदस्य कथनं करणीयम्। इहापि यथा स्यात् चेतयमानं प्रयोजयति चेतयति, अत्र चेतयति इति यत्रापि स्यात्। अत्र चुरादिणन्तं वर्तते। अत्र पुनः क्षेपः भवति यदि तर्हि अत्राप्युच्यते अणिग्रहणम् इदानीं किमर्थं स्यात्। अर्थात् भवतः कथनं यद् वर्तते यत् चुरादिणिजन्तः यः धातुः वर्तते तस्मादपि परस्मैपदस्य नियमनम् अनेन सूत्रेण भवति। तत्र आक्षेपः भवति यदा चुरादिणिच् एव अत्र गृह्यते तर्हि तश्चुरादौ चुरादिषु धातुषु तत्र कश्चन धातुः तत्र अण्यन्तावस्थायां न भवति। सर्वेपि धातवः तत्र अण्यन्तावस्थायां एव भवन्ति। अणौ यः कर्ता या अणौ अकर्मकात् धातोः विषये यः चित्तवत् कर्तृकः धातुः तस्मात् ण्यन्तात् तस्मात् धातोः परस्मैपदस्य नियमनं भवति। एतस्य स्वरूपस्य विचारः कथं स्यात् इति प्रश्नः। यदि तर्हि अत्रापि इष्यते अणिग्रहणम् इदानीं किमर्थं स्यात्। एतस्मिन् विषये उच्यते अकर्मकग्रहणम् अण्यन्तविशेषणम्। अत्र अकर्मकग्रहणम् अण्यन्तविशेषणं वर्तते। अकर्मकग्रहणम् अण्यन्तविशेषणं यथा विज्ञायते एतस्य तात्पर्यं कैयटः प्रस्तौति। अणौ इत्यस्य यद्यपि प्रयोजनम् अस्ति, अणौ इत्यस्य यद्यपि प्रयोजनम् अस्ति आरोह्यमाणं प्रयुङ्क्ते आरोहयते इत्यत्र अनेन परस्मैपदं मा भवेत्। तस्य परस्मैपदस्य निषेधार्थम् अत्र अणु इति ग्रहणं वर्तते इति वक्तुं शक्यते। तथापि प्रयोजनान्तरमपि अस्ति इति भाष्यकारः दर्शयति। एतस्य प्रयोजनमपि किञ्चित् वर्तते, तस्य विषये भाष्यकारः दर्शयति। अतएव इत्थं कथनं वर्तते। अत्र आरोह्यमाणं प्रयुङ्क्ते आरोहते इत्यत्र किमस्ति। अत्र आरोह्यमाणम् इत्यत्र यस्य प्रेरणांशः अविवक्षितः भवति निवृत्तप्रेषाण चतुर्थकक्षे। अयं विचारः तत्र पूर्वसूत्रे समागतः। यच्च सूत्रणेरडु यत्कर्मणो चेत् कर्ता सकर्ता न्याध्याने णेरडौ यत् कर्म
णौ चेत सकर्ता नाध्याने इति सूत्रे एवं भूतः विचारः तत्र आरोहयते हस्ति इति स्वरूपं तत्र आगतम् तस्मिन् विषये विचारः सञ्जातः अतएव आरोहयते आरोह्यमाणं प्रयुक्त्वा आरोहते इत्यत्र अनेन मा भूत परस्मैपदम् अर्थात एतदर्थम् अत्र एतत् सूत्रं वर्तते इति यदुक्तं वर्तते निमित्त प्रेषण चतुर्थ कक्षेयं ततो हेतुमत्र णिच् अत्र वर्तते तस्मिन् विषये अयं विचारः सञ्जातः एतस्मिन् विषये पुनः क्षेपः भवति अथ अक्रियमाणे अणिग्रहणे अकर्मग्रहणं कस्य विशेषणं स्यात् यतो यत्र आक्षेपः ये तर्हि इदमुच्यते अणिग्रहणम् इदानीं किमर्थं स्यात् इति भवतः प्रश्नः अकर्मग्रहणम् अण्यन्तविशेषणम् इति विज्ञात यथा तत्र उत्तरं दत्तं पुनः अत्र विचारः भवति चेत् अत्र अणिग्रहणं न क्रियते तर्हि अकर्मग्रहणं कस्य विशेषणं स्यात् इति प्रश्नः तदा उच्यते णेरिति वर्तते अर्थात बुध युध नश जनें क्रूदुरुसृभ्यो णे इति सूत्रात् अत्र णे इति वर्तते ण्यन्तात् परस्मैपदं स्यात् तो णे इत्यस्य अनुवर्तनं वर्तते तो ण्यन्तविशेषणं भवेत् तर्हि यदा अत्र ण्यन्तविशेषणमपि स्यात् तर्हि तत्र को दोषः कः दोषः अत्र भवेत् अत्र भाष्यकारः कथयति यदा एवं क्रियते तथा अत्र इहैव यथा स्यात् चेतयमानं प्रयोच्येतयति इत्यत्र तु स्यात् किन्तु अत्र न भवितुमर्हति आसयति शाययति अर्थात आस उपवेशने आस्ते इति शीं स्वापे शेते इति तो अत्र तु न भवितुमर्हति यतो हि अत्र एते धातवः अण्यन्तावस्थायां भवन्ति ण्यन्तावस्थायां भवन्ति अत्र तु चेतयमानं प्रयोजयति चेतयति इत्यादि तु तत्र ण्यन्तायाम् एव अवस्थायाम् एव ते भवन्ति उभयत्र अतः तत्रैव स्यात् अत्र तु न भवितुमर्हेत् इति अयं दोषः तदा एतत् समाधानं वक्ति भाष्यकारः सिद्धं तु अतस्मिन् णाविति वचनात् अर्थात् सिद्धमेतत् कथम् अतस्मिन् णौ यः अकर्मकः अतस्मिन् णौ यः अकर्मकः अतस्मिन् णौ यः अकर्मकः इत्यस्य किं तात्पर्यं तत्र इति वक्तव्यम् एतस्य सम्यक् तात्पर्यम् अत्र वक्ति कैयटः सा कथयति अत्र सिद्धं तु अतस्मिन् इत्यत्र यः तत् शब्दः वर्तते सः तत् शब्दः हेतुमण्णिच् इत्यस्य वाचकः तत् शब्देन हेतुमण्णिच् निर्दिश्यते अत्र अतस्मिन् यत्र हेतुमण्णिच् विद्यमानं न भवति तत्र अतस्मिन् माने हेतुमण्णिचः अविद्यमाने तस्मिन् सते यः णौ वर्तते अर्थात चुरादिभ्यो णिच् इत्यादि विहितः यः णिच् वर्तते तो णौ यः अकर्मकः तत्र एतस्य तत्र विचारः भवति इति तात्पर्यं वर्तते सिद्धमेतत् कथम् अतस्मिन् णौ यः अतस्मिन् तत्र प्रेरणार्थक णिचः अविद्यमाने यदा तत्र अणौ वर्तते अर्थात यत्र णि इति णिच् इति हेतुमण्णिचः हेतुमण्णिच् सूत्रेण विहितः नास्ति चुरादिभ्यो णिच् इति सूत्रेण विहितः णिच् वर्तते सः णिच् असः भवति तस्मिन् अतस्मिन् णौ अर्थात हेतुमण्णिच् इतः इति सूत्रात् विहितः णिच् तस्मात् भिन्नः यः णिच् वर्तते सः तस्मिन् णौ सः णिच् अत्र असः णिच् भवति इति तात्पर्यं तस्मिन् णौ अर्थात हेतुमण्णिच् भिन्नः यः णिच् प्रत्ययः तस्य अत्र ग्रहणं वर्तते स यः अकर्मकः भवति इति तात्पर्यं तो तत् शब्देन हेतुमण्णिच् निर्दिश्यते तस्यैव पूर्वसूत्रे उपादानात् अत्र बुधादिभ्यः तस्यैव संयमात् अत्र बुध इत्यादि सूत्रे तस्यैव ग्रहणं भवति इति
अत्र तात्पर्यं बोधयति। नागेश तत्र कैयटोऽपि तस्यैव पूर्वसूत्रस्य उपादानात् बुधादिभ्यः तस्यैव सम्भवात् तेन अयम् अर्थः। तस्य अर्थः कथा भवति, कथं भवति? अत्र अहेतुमण्यन्तः यः अकर्मकः, अहेतुमण्यन्तः यः कर्मकः चित्तवत् कर्तृकः, तस्मात् हेतुमण्यन्तात् परस्मैपदं भवति इति सूत्रस्य अणावकर्तृकात् चित्तवत् कर्तृकाच्च कर्तृकात् इत्यस्य तात्पर्यम् आयाति। पुनः शृण्वन्तु। अत्र अहेतुमण्यन्तः यः अकर्मकः धातुः स कथं भवेत्? चित्तवत् कर्तृकश्च भवेत्। तस्मात् हेतुमण्यन्तात् अर्थात हेतुमय सूत्रेण यत्र णिच प्रत्यय होता है तथा भूतः अण्यन्तः यः धातुः तस्मात् परस्मैपदस्य नियमनं भवति अणावकर्तृकात् चित्तवत् कर्तृकात् इति सूत्रेण। इति तात्पर्यम् एतत् सूत्रस्य ज्ञायते। तदा उच्यते एतत्तु भवितुम् अर्हति, किन्तु अत्र किं करणीयं भवेत्? तत्र अणौ इति यत् कथनं वर्तते तस्य यद् व्याख्यानम् अत्र तथा क्रियते यत् अतस्मिन् णौ इति यत् कथनं भवति अत्र सः अत्र तथा स्वीकार्य सूत्रभेदः भवेत्। सिद्ध्यति सूत्रं तर्हि विद्यते। यदा सूत्रभेदः भवति तर्हि त्यज्यते अयं न्यासः। यथा न्यासमेव अस्तु, यथा न्यासमेव अत्र स्वीक्रियते। ननु चोक्तम् अणावकर्तृकात् इति चुरादि णिचोण्यन्तात् परस्मैपद वचनम्। अणावकर्तृकात् इति चुरादि णिचोण्यन्तात् परस्मैपद वचनं यत् भवतः कथनं वर्तते पूर्वं तस्य कः किं समाधानं स्यात्? उच्यते नैष दोषः। अत्र दोषः नास्ति। अणौ इति कस्येदं णेर्ग्रहणम्। यतोहि अत्र यथा पूर्वत्र परिभाषा वर्तते व्याख्यानतो विशेषप्रतिपत्र ने सन्देहादर्शम्। यत्र क्वचित् सन्देहः भवति तत्र व्याख्याने निर्णयः क्रियते। अत्र अणौ इत्यस्य व्याख्यानं करणीयम्। अणौ इत्यत्र कस्य इदं णेर्ग्रहणं करणीयम्। तत्र उच्यते यस्मात् णेः प्राक् कर्म कर्ता वा विद्यते। अर्थात णेः विधानात् पूर्वं यत्र कर्म वर्तते अत्र कर्ता वा विद्यते तस्य णेः ग्रहणम् अत्र क्रियते। तद् भिन्नः अत्र तत्र अणौ इति स्यात्। तो न चेत् तस्मात् णेः प्राक् कर्ता वा विद्यते। तो यस्मात् णेः विधानात् पूर्वं यत्र कश्चन कर्म न भवति कर्ता वा न विद्यते स एव धातुः अत्र अकर्मकः भवति। यत्र कर्म कर्ता वा न विद्यते एतस्मात् णेः न च एतस्मात् णेः अर्थात यः हेतुमण्यच भवति तस्मात् नहीं तत्र चुरादेणिच यद् भवति तो चुरादेणिचः प्राक् तत्र कर्म कर्ता वा न वर्तते इस्मात् हेतोः अत्र अणु इत्यत्र णीपदेन तत्र चुरादेणिचः ग्रहणं भवति। अपि तु हेतुमत् हेतुमति च इति विहितः याणिच तस्य ग्रहणं क्रियते। अतः तत्र न कश्चन दोषः। अपरं सूत्रं वर्तते यत् परस्मैपदस्य नियमनस्य बाधकः वर्तते तत्सूत्रं वर्तते न पादम्याङ्ग्यमाङ्ग्य सपरि मुह रुचि नृति वदवसः। एतत्सूत्रं तत्र एतेभ्यः पादिषु धातुभ्यः तत्र परस्मैपदस्य नियमनस्य अण्यन्ता एभ्यः अण्यन्तेभ्यः परस्मैपदं न भवति तो आत्मैपदं भवति इति विचारः वर्तते। पादिषु धेटः उपसंख्यानं कर्तव्यं धापयेते शिशुमेकं समीचि इत्यत्र अयं विचारः जातः। अत्र पादिषु धेट धातोः अत्र उपसंख्यानं करणीयं यस्य अत्र प्रयोगः अत्र दर्शितः धापयेते शिशुमेकं समीचि। अत्र धापयेते इत्यत्र अण्यन्तात् परस्मैपदस्य नियमनं न भवति अत्र तत्प्रवाद्य अनेन सूत्रेण तस्य निषेधः जायते। अग्रे सूत्रं वर्तते तत्र
लुटि च क्लृपः। तो लुटि च क्लृपः इति यत् सूत्रं वर्तते स अपि तत्र अत्र प्रश्नः भवति। अत्र लुटि च क्लृपः, क्लृप धातोः लुटि तत्र लुटि विषये अत्र परस्मैपदस्य नियमनं करणीयम् इति सूत्रस्य अत्र विचारः भवति। प्रश्नः भवति अत्र लुटि क्लृपः इत्येव सूत्रमस्ति, चकारः किमर्थः वर्तते? तदा उच्यते स्यसनोरित्येतत् अनुकृष्यते। अर्थात् यथा तासः अत्र लुटि इत्यनेन ग्रहणं भवति, अतएव तत्र अत्रापि स्यसनोरित्यस्यापि ग्रहणं स्यात्। अर्थात् स्य विषये सन विषयेपि आत्मनेपदं भवति, यथा तास विषये आत्मनेपदं भवति क्लृप धातोः, तदर्थम् अत्र चकार ग्रहणं वर्तते। अत्र एतस्य विषये उच्यते यदि तर्हि नान्तरेण चकार अनुवृत्तिर्भवति द्विध्वो लुङ् इत्यत्रापि चकारः कर्तव्यः, विभाषा इत्यनुकर्षणार्थः। अर्थात् यदा चकारेणैव चकारं विना तत्र अनुवृत्ति न भवितुमर्हति, तो द्विध्वो लुङ् इति सूत्रे यत्र वाक्यशः इति सूत्रात् वा इत्यस्य अनुवर्तनं भवति, तर्हि द्विध्वो लुङ् च इति सूत्रं स्यात्। तेन चकारश्चकारेण अत्र वा इत्यस्य अनुकर्षणं भवेत्। अथ इदानीम् अन्तरेणापि चकारम् अनुवृत्तिर्भवति, इहापि नार्थश्चकारेण चेत् अत्र द्विध्वो लुङ् सूत्रे चकारं विनापि अत्र वाक्यशः इति सूत्रात् वा ग्रहणस्य अनुवृत्तिर्भवितुमर्हति, तर्हि अत्रापि स्यसनो इत्यस्य अनुकर्षणार्थं च इत्यस्य आवश्यकता नास्ति। एवं रूपेण अत्र च इत्यस्य यदि प्रत्याख्यानं भवति, किन्तु स्पष्टप्रतिकृत्यर्थं तस्यापि ग्रहणं कर्तुं शक्यते। एवञ्च सर्वे चकाराः प्रत्याख्यान्ते, अर्थात् यत्र यत्र अनुकर्षणार्थम् अनुवृत्त्यर्थं वा यत्र सूत्रे चकारः कृतः वर्तते तत् चकारस्य अनुवृत्तेः फलं नास्ति। तथापि तत्र अनुवृत्त्यर्थं क्वचित् तत्र एवं स्वीकरणीयं यत्र स्वरितत्वप्रतिज्ञा नास्ति किन्तु तस्य अनुकर्षणम् आवश्यकम्, अनुवृत्तिर्वा आवश्यकी भवति, तत्र सूत्रकारेण चकारः क्रियते, तेन चकारेण अनुवृत्तिर्भवति। यत्र चकारं विनैव तत्र अनुवृत्तेः अनुकर्षणं वा वर्तते तत्र स्वरितत्वप्रतिज्ञानं भवति इति कल्पनीयं। फलतः तत्र ये चकाराः तत्त्वसूत्रे से गृहीताः सन्ति तेषां प्रत्याख्यानो न भवति, किन्तु यदा स्वरितत्वप्रतिज्ञानं तत्रापि स्वीक्रियते तदा तत्र तेषां प्रत्याख्यानं भवितुमर्हति। किन्तु सूत्रकारेण तत्र सूत्रे चकाराः अनुवृत्त्यर्थं यत्र विहिताः सन्ति तत्र तेषु स्थलेषु स्वरितत्वप्रतिज्ञं नास्ति इति पाणिनिदृशा कल्पयितुं शक्यते। एवं रूपेण अत्र एतः अयं तृतीयः पादः एतस्य अध्यायस्य अत्र स्वकीयं स्वरूपं शमयति इत्येव उक्त्वा सर्वान् प्रणम्य विरमामि। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।